हरिः ओं श्रीगुरुभ्यो नमः महापेरियवा शरणं सुन्दरकाण्डं प्रथमः सर्गः समुद्रलङ्घनं वर्सेस् 191 to 200 तद्दृष्ट्वा चिन्तयामास मारुतिर्विकृताननं कपिराजेन कथितं सत्त्वमद्भुतदर्शनम् छायाग्राहि महावीर्यं तदिदं नात्र संशयः सतां बुद्ध्वार्थतत्त्वेन सिंहिकां मतिमान् कपिः व्यवर्धत महाकायः प्रावृषीव बलाहकः तस्य साकायमुद्वीक्ष्य वर्धमानं महाकपेः वक्त्रं प्रसारयामास पातालान्तरसन्निभम् घनराजीव गर्जन्ती वानरं समभिद्रवत् सददर्श ततस्तस्या विवृतं सुमहन्मुखम् कायमात्रं च मेधावी मर्माणि च महाकपिः स तस्या विवृते वक्त्रे वज्रसंहननः कपिः संक्षिप्य मुहुरात्मानं निष्पपात महाबलः आस्येतस्यानिमज्जन्तं ददृशुः सिद्धचारणाः ग्रस्यमानं यथा चन्द्रं पूर्णं पर्वणि राहुणा ततस्तस्य नखैस्तीक्ष्णैः मर्माण्युत्कृत्य वानरः उत्पपाताथ वेगेन मनः सम्पात विक्रमः तां तु दृष्ट्या च धृत्या च दाक्षिण्येन निपात्य हि स कपिप्रवरो वेगात् ववृधे पुनरात्मवान् हृतहृत्सा हनुमता पपात विधुराम्भसि स्वयंभुवेव हनुमान् सृष्टस्तस्या निपातने